જય શ્રી સ્વામિનારાયણ. આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ. આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય. આપણું જીવન ધર્મ, જ્ઞાન, વૈરાગ્ય, ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ. તીર્થધામ સરદારને આંગણે ઉજવાયેલ પવિત્ર અધિક માસમાં શ્રી હરિવાક્ય સુધા સિંધુ હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપી. સહસ્રશીરેખા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકૌ સર્વતઃ સ્પૃતપાત્યતિષ્ઠદશાંગુલમ પુરુષ એવેતકૌ સર્વં જદભૂतं જશ્ચ ભાવ્યમ ભૂતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ एतावानस्य महिमा तो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽस्येहा भवत् पुनः ततो विख्वं व्यक्रामत्साशनम् मया कृष्णेन निहताः सार्जुनेन रणेषु ये प्रवर्तयिष्यन्त्यसुरा स्ते त्वधर्मं यदाक्षितो धर्मदेवात् तदा भक्तात् अहं नारायणो मुनिः जनिष्ये कौशले देशे भूमो हि समगो द्विजः मुनिशापानृतां प्राप्ता नृषिंस्तात तथोद्धवम् ततो वीतासुरेभ्योः सधर्मां स्थापयन् ज बोलो स्वामीनारायण भगवाननी जय. श्री हरिकृष्ण महाराजनी जय. श्री राधारमण देवनी जय. श्री लक्ष्मी नारायण देवनी जय. श्री नर नारायण देवनी जय. श्री गोपीनाथ जी महाराजनी जय. श्री मदन मोहन जी महाराजनी जय. श्री काष्ठभंजन देवनी जय. अथ दुर्गपुर मध्यम प्रकरणस्य चतुर्थस्तरङ्गः स्वामिनारायणाय स्वाहा. शकाब्दे विक्रमार्कस्य गजाश्ववसुभूमिते नभसः शुक्लपञ्चम्यां वचोमृतमिदं हरेः स्वामिनारायणाय स्वाहा. तत्र दुर्गपुरे दुर्ग उत्तमस्यास्य वेश्मनः वितर्दौ प्रत्यगास्यस्य न्यषीदस्वासने सतु स्वामिनारायणाय स्वाहा. सीताम्बरः परिवृतो नानादेशागतेर्निजैः त्यागिभिर्गृहिभिर्भक्तैः स्वाननार्पितदृष्टिभिः स्वामिनारायणाय स्वाहा. मल्हाररागेण यशो गीयमानं ससाधुभिः श्रुत्वा कृष्णस्य संवृष्टः सतो पृच्छत्पुरः स्थितान् स्वामिनारायणाय स्वाहा. धर्मनिष्ठस्य भक्तस्य यापत्कालः क्व चापतेत् यत्र धर्मे रक्षमाणे भक्तिर्गच्छेद्रमापतेः स्वामिनारायणाय स्वाहा. भक्तौ वा रक्ष्यमाणायां गच्छेद्धर्मः सुरक्षितः तदा रक्षकस्य कार्यात् त्यागो वा कस्य साधवः स्वामिनारायणाय स्वाहा. इति पृष्टे भगवता ब्रह्मानन्दस्तमब्रवीत् भवान्येन प्रसन्नः स्यात् तद्धि कार्यं मुमुक्षुणा स्वामिनारायणाय स्वाहा. भवेत् प्रसन्नो हि भवान् यदि धर्मस्य रक्षया धर्म एव तदा रक्ष्यो यदि भक्त्या तदा तु सा स्वामिनारायणाय स्वाहा. तमुवाच हरिर्यर्हि प्रत्यक्षो भगवान् भवेत्
तदा तु सम्भवेदेवं किं कार्यम तथा यदि स्वामिनारायणाय स्वाहा। एतत् प्रश्नोत्तरं वक्तुं न शक्नोत्स यदा तदा हरिदाह तदा कार्यम् एकं कृष्णस्य चिन्तनं स्वामिनारायणाय स्वाहा। सर्वथा येन तु कृतम् अखण्डं कृष्णचिन्तनं धर्मः सुरक्षितस्तेन भक्तिश्चात्र न संशयः स्वामिनारायणाय स्वाहा। इत्युक्त्वा पुनरप्राक्षिन्माहात्म्यातिशयं हरेः जानीयादस्तु पतितः पावनत्वादिलक्षणं स्वामिनारायणाय स्वाहा। सकृद् उच्चारितेनापि नाम्ने केनेव मापतेः सद्य एव विनश्यन्ति पातकानि महान्त्यपि स्वामिनारायणाय स्वाहा। एवं विदस्तस्य पुंसः कथं धर्मे दृढस्थितिः स्यात् तद्ब्रूतेति ते पृष्टाः सम्यग् नोचु सदुत्तरं स्वामिनारायणाय स्वाहा। यदा तदा स विभुः कृष्णमाहात्म्यवेदिना विचार इत्थं कर्तव्यस्तेन स्वहृदये दृढः स्वामिनारायणाय स्वाहा। मया त्वेकान्तिकेनैव भाव्यमस्ति हरेरतः अखण्डं चिन्तनं तस्य कर्तव्यं तस्य साधनं स्वामिनारायणाय स्वाहा। धर्म एव च कृष्णस्य सर्वदास्त्यतिवल्लभः यतस्तदर्थमेवासो जायतेऽत्र युगे युगे स्वामिनारायणाय स्वाहा। तद्रुहश्च निहन्त्येव स ह्यधर्मरिपुः प्रभुः अतो धर्मे मया स्थेयं भेतव्यं जाघकर्मणः स्वामिनारायणाय स्वाहा। काम क्रोधादिषु च मे यदि वृत्तिर्गमिष्यति विक्षेपो भविता तर्हि तावान्वे कृष्णचिन्तने स्वामिनारायणाय स्वाहा। अतः कृष्णं विना अन्यत्र यथा वृत्तिः क्वचिन्मम नैव यायात् तथा नित्यं मया वृत्त्यं तदात्मना स्वामिनारायणाय स्वाहा। एवं विचार्य यः कृष्णं भजेतानन्यमानसः स तु धर्मात्पतेन्नेव प्राप्नुयाच्चोत्तमां गतिं स्वामिनारायणाय स्वाहा। ब्रह्मानन्दोऽथ तं नत्वा साधुः पप्रच्छ सत्पदे कूर्म इत्थं विचारं हि त्वत्प्रसादाद् वयं हृदि स्वामिनारायणाय स्वाहा। तथाप्यखण्डं ते कृष्ण ध्यायतेनेव चिन्तनं तत्र किं कारणं तन्मे सर्वज्ञो वक्तुमर्हसि स्वामिनारायणाय स्वाहा। श्रीहरिर्वाच स्वामिनारायणाय स्वाहा। तच्छ्रद्धा न्यूनतैवात्र हेतुरित्यवगम्यतां श्रद्धाल्प्ये कृष्णमाहात्म्यवेदनाल्प्यमपि यतां स्वामिनारायणाय स्वाहा। सति तस्मिंश्च भगवन्निष्ठयाल्प्यम् अपीयताम् अतः कृष्णस्य माहात्म्यं वेद्यमादो मुमुक्षुभिः स्वामिनारायणाय स्वाहा। तत्वित्थमवगन्तव्यं भगवान् पुरुषोत्तमः सर्वदैवातिशुद्धोऽस्ति स्वतन्त्रो विक्रियस्तथा स्वामिनारायणाय स्वाहा। माया पुरुष तत्कार्य संबन्धात् प्राग्यथा शुचिः तथैव सोऽस्ति तत्स्थोऽपि निर्लेपो गगनं यथा स्वामिनारायणाय स्वाहा। ताम्रादयो भूनिहिता धातवो यान्ति विक्रियां यथा तथा न हि स्वर्णं शुद्धत्वाद्याति विक्रियां स्वामिनारायणाय स्वाहा। एवं मायिकसम्बन्धात् जीवेशा यान्ति विक्रियां यथा तथा न भगवान् अतिशुद्धो नराकृतिः स्वामिनारायणाय स्वाहा। एवं कृष्णस्य माहात्म्यं यस्तु विद्याद् अलौकिकं लौकिका विषयास्तस्य तुच्छतां यान्ति सर्वशः स्वामिनारायणाय स्वाहा। रम्यः स्वर्ग्या अपि च ते तस्य स्युर्हिमलोपमः कृष्णस्य स्यात् ततो खण्डं चिन्तनं तस्य निश्चितं स्वामिनारायणाय स्वाहा। माहात्म्यवेदिनामेव कीर्तिर्भुव्यस्ति भूयसि भक्तानाम् उद्धवादीनां श्रीकृष्णानन्यचेतसां स्वामिनारायणाय स्वाहा। माहात्म्यज्ञानहीनस्तु पदार्थेऽल्पेऽपि मुह्यति अतस्तत्सर्वथा गेयं भवबन्ध मुमुक्षुभिः स्वामिनारायणाय स्वाहा। माहात्म्यबोधैव हरेरखण्डं शक्तो विधातुं हृदि चिन्तनं स्यात् इति प्रभोस्तास्य सुधाभवाचं निपीय सोऽन्ये जहृषुश्च सन्तः स्वामिनारायणाय स्वाहा। इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ 37अधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा।
अथ दुर्गपुरमध्यमप्रकरणस्य पञ्चमस्तरङ्गः स्वामिनारायणाय स्वाहा। शकाब्दे विक्रमार्कस्य गजाश्ववसुभूमिते नभसः शुक्लसप्तम्यां वचोमृतमिदं हरेः स्वामिनारायणाय स्वाहा। तत्र दुर्गपुरे दुर्ग उत्तमक्षितिपस्य सह वासुदेवाङ्गणे वेद्यां चक्रकेशमुपाविशत् स्वामिनारायणाय स्वाहा। सीतवासावृतो भक्तेस्त्यागिभिर्गृहिभिश्च सह गायतो हरिपद्यानि वीरमय्या ब्रवीत्सतः स्वामिनारायणाय स्वाहा। योऽत्र स्याद्भगवद्भक्तः सम्पाद्यं तेन तु द्वयम् एकः पतिव्रता धर्मः शौरवीर्यं तथेतरत् स्वामिनारायणाय स्वाहा। यथा पतिव्रता प्रीत्या भर्तारं सेवते सदा अंधं वा रोगिणं वृद्धं कुरूपं वापि निर्धनं स्वामिनारायणाय स्वाहा। सातं विनान्यं पुरुषं सुरूपं तरुणं च वा हृदापि नेच्छति क्वापि गुणिनं वापि कामुकं स्वामिनारायणाय स्वाहा। दरिद्रापि न राजानं स्पृहयन्तमपीक्षते तथा कृष्णेतरद्वस्तु भक्तो न मनसेच्छति स्वामिनारायणाय स्वाहा। पतिव्रता धर्म एवं भक्तस्येत्यवधार्यतां पालयन्नमुमे वेह भक्त एकान्तिको भवेत् स्वामिनारायणाय स्वाहा। तथैव शूरवीरत्वं कृष्णनिन्दा सहिष्णुता न हि शूरो राजनिन्दां सहेत क्वापि तत्सृतः स्वामिनारायणाय स्वाहा। साधूनां समदृक्त्वादि सर्वत्रात्मेश्वरेक्षया पक्षपातस्तु भक्तेषु कार्य एव न पापिषु स्वामिनारायणाय स्वाहा। ध्रुव प्रह्लादासनक नारदाद्या अपि ध्रुवं पक्षपातं हरो चक्रुस्तदीयेषु च नाघिषु स्वामिनारायणाय स्वाहा। पक्षपातात् तु भगवद्विमुखेषु भवेत् ध्रुवम् इह वान्यत्र धनुषि तत्साम्यं नात्र संशयः स्वामिनारायणाय स्वाहा। एषा वार्ता सादरं धारणीया सर्वैर्भक्तिर्मत्सृतेर्मन्निदेशात् इत्थं वाचं तस्य ते सन्निशम्य प्रापुस्तोषं साधवश्चामृताभां स्वामिनारायणाय स्वाहा। इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ 38+100तमस्तरङ्गः स्वामिनारायणाय स्वाहा। अथ दुर्गपुरमध्यमप्रकरणस्य षष्ठस्तरङ्गः स्वामिनारायणाय स्वाहा। शकाब्दे विक्रमार्कस्य गजाश्ववसुभूमिते शुक्लाष्टम्यां नभो मासे वचोमृतमिदं हरेः स्वामिनारायणाय स्वाहा। तत्र दुर्गपुरे दुर्ग उत्तमक्षितिपस्य सह वासुदेवाङ्गणे वेद्यां न्यषीदत्स्वासने प्रभुः स्वामिनारायणाय स्वाहा। सीताम्बरधरो भक्तिः सोनेके हि परितो वृतः सद्गीतकृष्णपद्यानि श्रुत्वा हृष्टो ब्रवीत्सतः स्वामिनारायणाय स्वाहा। अत्रैके यवनैस्तुल्या वदन्त्येवं हि पूरुषः गङ्गोदकं चान्यजलं दृश्यते तुल्यमेव हि स्वामिनारायणाय स्वाहा। शालग्रामशिला चान्यशिला तुल्ये उभे अपि तुलसी चान्यवृक्षाश्च विप्रः शूद्राश्च सन्निभः स्वामिनारायणाय स्वाहा। अन्नं कृष्णप्रसाद्यन्यद् अन्नं चापीक्ष्यते समम् एकादश्यां चान्यदीनप्युपवासः समस्तथा स्वामिनारायणाय स्वाहा। स्वकीया परकीया च स्त्री समेवेह दृश्यते रामकृष्णादयश्चान्ये दृश्यन्ते हि नरः समाः स्वामिनारायणाय स्वाहा। एवं सत्यपि तद्भेदो यो लोके दृश्यते स तु अदीर्घदृष्टिभिः पुंभिर्मृषा क्लृप्तोऽस्ति वा इति स्वामिनारायणाय स्वाहा। अतो यवियसः साधून् इह पृच्छामि सर्वशः एतो विधिनिषेधो किं कल्पितो वा ऋतो मतो स्वामिनारायणाय स्वाहा। कनीयां सोऽथ सन्तस्तु तमूचुस्तौ ऋतौ प्रभो अन्यथा स्वर्गनरकौ भवेतां हि निराश्रयौ स्वामिनारायणाय स्वाहा। इत्याकर्ण्य स तद्वाक्यं कनीयांसोऽपि साधवः यूयं सुष्ठु विजानीथेत् युक्तो वाच तदुत्तरं स्वामिनारायणाय स्वाहा। महर्षिभिर्यच्छास्त्रेषु प्रोक्तमस्ति ऋतं हि तत् सद्यो दृष्टे तत्फलेऽपि दृश्यन्तेऽन्ते तु तत् खलु स्वामिनारायणाय स्वाहा। यथाति महताढ्येन वणिजा हुण्डिकात्मने दत्ता लिखित्वा च भवेन्मुद्रिताढ्योपरि क्वचित् स्वामिनारायणाय स्वाहा। साक्षाद्धस्तस्थितायां तु तस्यामेकापि मुद्रिका
मुद्रिका न दृश्यते तथाप्यस्यां सन्त्येव बहुमुद्रिकाः स्वामिनारायणाय स्वाहा यतो देशान्तरेप्येतां दृष्ट्वा ध्यस्ता ददाति कर्तव्य एव विश्वासस्ततोऽस्यां सर्वथात्मना स्वामिनारायणाय स्वाहा महर्षिभिस्तथैवात्र स्मृतिरूपा हि हुण्डिका लिखितास्तीति तत्प्रोक्तं फलं विधिनिषेधयोः स्वामिनारायणाय स्वाहा सकलं सत्यमेवास्ति संशयो नात्र विद्यते एवं विश्वसितव्यं हि नृभिरास्तिकबुद्धिभिः स्वामिनारायणाय स्वाहा नास्तिकास्तु नरा यान्ति यथेष्टाचरणे रताः महतो नरकानेव सत्यमेतद्वचो मम स्वामिनारायणाय स्वाहा पप्रच्छाथ कनीयास्तम् आत्मानन्दो महाप्रभो अनिप्सिता अपि कुतो विशन्त्यर्थास्तु चेतसि स्वामिनारायणाय स्वाहा श्रीहरिः प्राह चित्तं तु वर्तते मधुवन्मुने अतिस्निग्धमतस्तत्र सर्वमेव हि सज्जति स्वामिनारायणाय स्वाहा द्रष्टः श्रुता वा ये त्वर्था अप्रिया वा प्रिया अपि सर्वेऽपि तेऽत्र सज्जन्ति स्वभावोऽस्ति दृशोऽस्य हि स्वामिनारायणाय स्वाहा अतो हि भगवद्भक्ता दृश्यात् तस्मात् पृथक् स्थिते तद्द्रष्टर्यात्मनि स्वत्वं मन्यन्ते निर्विकारिणि स्वामिनारायणाय स्वाहा तस्मान् मुमुक्षुणा पुंसा दोषान् दृष्ट्वा स्वचेतसः नातिखेदो विधातव्य आत्मा ज्ञेयस्ततः पृथक् स्वामिनारायणाय स्वाहा आत्मरूपेण भगवद्भक्तिः कार्या निरन्तरं तयैव सर्वदोषाणां क्षयो मुक्तिश्च सिद्ध्यति स्वामिनारायणाय स्वाहा इति हरेर्वचः सोऽमृतं मुनिः सकलसाधवोऽन्ये निपीय च हृदि दधुर्मुदान्येऽपि तत्सृता निजहितोद्यतं तं ववन्दिरे स्वामिनारायणाय स्वाहा इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ 1940-अधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा अथ दुर्गपुरमध्यमप्रकरणस्य सप्तमस्तरङ्गः स्वामिनारायणाय स्वाहा शकाब्दे विक्रमार्कस्य गजाश्ववसुभूमिते एकादश्यां नभः शुक्ले वचोऽमृतमिदं हरेः स्वामिनारायणाय स्वाहा तत्र दुर्गपुरे दुर्ग उत्तमक्षितिपस्य सह वासुदेवालयस्याग्रे न्यषिदच्चक्रकोत्तमे स्वामिनारायणाय स्वाहा त्यागिभिर्गृहिभिर्भक्तैः परितश्चसितांशुकः पुरःस्थानब्रवीत् साधुन् भक्तानन्याश्च स स्वयं स्वामिनारायणाय स्वाहा अद्यास्त्येकादशी सन्तस्तस्याः कार्यं व्रतं यथा सर्वेषाम् औद्धवीयानां तथैवाहं वदामि वः स्वामिनारायणाय स्वाहा अशेत भगवान् पूर्वम् इन्द्रियाणि मनस्तथा अन्तर्मुखानि कृत्वेव योगनिद्रा सुखप्रदः स्वामिनारायणाय स्वाहा नाडीजङ्घात्मजस्तर्हि दानवो मुरनामकः तमाजुहाव युद्धार्थं बुबुधे स तदा प्रभुः स्वामिनारायणाय स्वाहा एकादशेन्द्रियेभ्योऽथ तस्य तेजो भवन्महत् एकीभूतं च तद्दिव्यकन्यारूपम् अभूत्तदा स्वामिनारायणाय स्वाहा दृष्ट्वा तद्रूपमसूरो मुह्यंस्ताम् अवदच्छुभे त्वं मां वरय भद्रं ते भविष्यति न संशयः स्वामिनारायणाय स्वाहा कन्योवाच मम त्वस्ति प्रतिज्ञा दानवोत्तम युधि मां योजयद्वीरो वरयेऽहं तमेव हि स्वामिनारायणाय स्वाहा ततस्तयोरभूद्युद्धं तुमुलं तत्र सामुरम् अहनत्तेन भगवांस्तस्यै तुष्टो ब्रवीद्वचः स्वामिनारायणाय स्वाहा वरं वरय कल्याणि मम कार्यं महत्कृतं त्वया ततः प्रसन्नोऽस्मीत्युक्ता सा चाब्रवीत् प्रभुं स्वामिनारायणाय स्वाहा एकादशेन्द्रियेभ्योऽहं निरन्नेभ्यस्तव प्रभो जातेत्येकादशी नाम्ना विश्रुतास्यां तपस्विनी स्वामिनारायणाय स्वाहा एकादशी तिथौ सर्वे कुर्युर्मम व्रतं सदा ग्राम्याहारो न दातव्य इन्द्रियेभ्यस्तदाखिलैः स्वामिनारायणाय स्वाहा निराहारव्रतवतां पुरुषार्थचतुष्टयं सिद्धयेदिति वरं देहि प्रसन्नो यदि मे प्रभो स्वामिनारायणाय स्वाहा तथास्त्विति वरो दत्तस्तदा तस्येतु विष्णुना अत एव व्रतं ह्येतत् सर्वे हि कार्यं प्रयत्नतः स्वामिनारायणाय स्वाहा एषा कथा पुराणोक्ता संक्षेपात् कथिता मया धर्मशास्त्र
शास्त्रविदिताः पाल्या एकादश्यां यमा अपि स्वामिनारायणाय स्वाहा लोभ काम क्रुधाम कार्य संकल्पोऽपि न वै हृदि अहोरात्रं विष्णु भक्ति कर्तव्या श्रवणादिका स्वामिनारायणाय स्वाहा इन्द्रियैर्गाम्य विषयग्रहणे तु कृते व्रतं भग्नमेवोपवासस्तु ज्ञातव्यः पशुलङ्घनं स्वामिनारायणाय स्वाहा इन्द्रियैर्ग्राम्य विषयान् गृह्णन् यः कुरुते व्रतं तस्योपरि हरिर्नेव प्रसादं कुरुते क्वचित् स्वामिनारायणाय स्वाहा इन्द्रियाहाररहितः श्वेतद्वीपस्थमुक्तवत् यस्तस्मै भगवान् शीघ्रं प्रसीदति न संशयः स्वामिनारायणाय स्वाहा कृष्णस्य दर्शनं कीर्तिश्रवणं गुणकीर्तनं पूजास्तुतिर्नतिः कार्या स्वशक्त्या च प्रदक्षिणा स्वामिनारायणाय स्वाहा कृष्णप्रसादमाहात्म्याद् भक्ष्यं नान्नं त्वनापदि विनाकाशनी क्रिया मन्या क्रिया कार्या न तत्र च स्वामिनारायणाय स्वाहा श्वेतद्वीपस्थिता मुक्तः सदैतत् कुर्वते व्रतम् अस्माभिस्तु सकृत्कार्यं पक्षमध्य इदं व्रतं स्वामिनारायणाय स्वाहा श्वेतमुक्तसमत्वाप्त्यै कार्येच्छा सदा हृदि कृष्णादपि तदेवार्थ्यं पूजनान्तेन चेतरत् स्वामिनारायणाय स्वाहा इत्येकादशिका वार्तां विधाय स पुनः सतः प्रोवाच ज्ञानयज्ञस्तु कार्यो नित्यं मदाश्रितैः स्वामिनारायणाय स्वाहा जगत्सृष्ट्वा पुरा ब्रह्मा प्रोवाच सकलाः प्रजाः युष्माभिः सर्वदा यज्ञो विधातव्यो यथोचितं स्वामिनारायणाय स्वाहा तेनैव हि परं श्रेयः सर्वासां वो भविष्यति एवं विश्वसृजा पूर्वं कृतास्त्याज्ञा हि सर्वतः स्वामिनारायणाय स्वाहा ततः प्रवृत्तिनिष्ठा ये राजसास्तामसा जनाः राजसांस्तामसानेव द्रव्ययज्ञांस्तु ते व्यधुः स्वामिनारायणाय स्वाहा निवृत्तिमार्गनिरतः सात्विकः सात्विकान्मखान् चक्रुर्ज्ञानमयानेव हिंसा वीरहितान्नरः स्वामिनारायणाय स्वाहा निवृत्तिमार्गे सन्त्यन्ये योगयज्ञादयो मखाः तत्रापि ज्ञानयज्ञस्तु मया श्रेष्ठतया मतः स्वामिनारायणाय स्वाहा अंतर्दृष्ट्या वर्तनं यद्भक्तस्य कमलापतेः ज्ञानयज्ञः स कथितः सर्वयज्ञोत्तमोत्तमः स्वामिनारायणाय स्वाहा स्वान्तरे वा बहिः कृष्णमूर्तेरेव समीक्षणं यत्सान्तर्दृष्टिरुदिता बहिर्दृष्टिर्मतेतरा स्वामिनारायणाय स्वाहा श्रवणं कीर्तनं विष्णोः अर्चनादि च यद्बहिः क्रियते सर्वमप्येतद् अन्तर्दृष्टितया मतं स्वामिनारायणाय स्वाहा हृदि ध्यात्वा हरिं साक्षात् तस्य यच्चार्चनादिकं क्रियेत सा च भक्तस्य ज्ञातव्यान्तर्दृशिः खलु स्वामिनारायणाय स्वाहा कृष्णस्यांशास्तु ये जीवा ज्ञानयज्ञं त एव हि इमं कर्तुं शक्नुवन्ति नेतरे तु कदाचन स्वामिनारायणाय स्वाहा मनः षष्ठानीन्द्रियाणि पञ्च योजयितुं हरौ अशक्ता इतरे त्वेषां वर्तन्ते वश एव हि स्वामिनारायणाय स्वाहा ममेवांश इति श्लोके गीतायाम् अर्जुनं प्रति अयमेवार्थ उदितः श्रीकृष्णे नेति दृश्यतां स्वामिनारायणाय स्वाहा कृष्णनिष्ठास्तु ये धर्मास्तेंशाः प्रोक्तमहर्षिभिः आगच्छन्ति हरेस्ते हि प्रपन्नेषु दयानिधेः स्वामिनारायणाय स्वाहा कृष्णसाधर्म्यमापन्नः शिष्या विद्यागुरोरिव ये ते त्वंशां हरेः प्रोक्ता जीवा इत्यवगम्यतां स्वामिनारायणाय स्वाहा इन्द्रियादेर्जये शक्तिस्तेषामेव हि वर्तते कृष्णे च योजने तस्य न त्वन्यस्य तु कस्यचित् स्वामिनारायणाय स्वाहा सत्संगिनो न स्थयूयम् इन्द्रियाणां वशे यतः कृष्णांशा अत एव स्थ त्विति जानित निश्चितं स्वामिनारायणाय स्वाहा ज्ञानयज्ञोदतेर्भाव्यं तद्वशस्थैर्मदाश्रितैः इदमेव हि सर्वेषां सच्छास्त्राणां रहो मतं स्वामिनारायणाय स्वाहा अहं च स्वाश्रितान् सर्वान् एतद् आज्ञापयामि वः सर्वदा ज्ञानयज्ञस्य अभ्यासः कार्य इति ध्रुवं स्वामिनारायणाय स्वाहा तेनैव श्वेतमुक्तानां पदवीमपि यास्यथ तादृशिच्छैव हृदये कार्या सर्वैर्मदाश्रितैः स्वामिनारायणाय स्वाहा न ज्ञानयज्ञे लसता विधेया सत्सङ्गेशोऽस्ति सुदुर्लभो यत्
इति प्रभोर्वागमृतं निपीय संतो गृहस्थाश्च मुदं ययुस्ते स्वामिनारायणाय स्वाहा। इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ 40+अधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा। अथ दुर्गपुरमध्यमप्रकरणस्य 8मस्तरङ्गः स्वामिनारायणाय स्वाहा। शकाब्दे विक्रमार्कस्य गजाश्ववसुभूमिते 12 नभसः शुक्ले वचोऽमृतमिदं हरेः स्वामिनारायणाय स्वाहा। तत्र दुर्गपुरे दुर्ग उत्तमक्षितिपस्य सह वासुदेवलयस्याग्रे न्यषीदत्प्रवरासने स्वामिनारायणाय स्वाहा। सीताम्बरधरं भक्तिर्वृत्तं तं च सहस्रशः पप्रच्छ मुक्तानन्दः सन् प्राञ्जलिर्विनयानतः स्वामिनारायणाय स्वाहा। कश्चित् स्याद्भवतो भक्तस्तस्य चेतसि सर्वथा जिहासाधुः स्वभावानां स्याद्भक्तौ विघ्नकारिणां स्वामिनारायणाय स्वाहा। तथापि तेषां न त्यागं कर्तुं शक्येत तेन तु अत्र किं कारणं स्वामिन् वर्तते कृपया वद स्वामिनारायणाय स्वाहा। श्रीहरिरुवाच स्वामिनारायणाय स्वाहा। यस्य वैराग्यदौर्बल्यं वर्तेत स पुमान् मुने स्वस्य हातुं न शक्नोति दुःस्वभावान् समुद्यतः स्वामिनारायणाय स्वाहा। यथा दरिद्रः पुरुषः सद्वासोन्न गृहादिकं वाच्छन्नपि नाप्नोति तथासो स्वमनोरथं स्वामिनारायणाय स्वाहा। पुनः पप्रच्छतं मुक्तानन्दस्ते तस्य सत्पते केनोपायेन नश्येयुरिति पृष्टो ब्रवीद्धरिः स्वामिनारायणाय स्वाहा। स तु सेवां सदा कुर्यात् तीव्रवैराग्यशालिनां सावधानश्च वर्तेत कृष्णाज्ञायां निरन्तरं स्वामिनारायणाय स्वाहा। ततोऽस्मिन् जायते कृष्णकृपाति महती तया दुःस्वभावा विनाश्यन्ते सर्वेऽप्यस्य न संशयः स्वामिनारायणाय स्वाहा। शास्त्रोक्तानि साधनानि सन्त्यन्यान्यपि तेस्तु सः कालेन बहुनाप्नोति तत्सिद्धिं प्रयतो यदि स्वामिनारायणाय स्वाहा। इति वाक्यसुधां हरेः स पीत्वा मुनिवर्यस्तु मुदं परामवापत्। इतरेऽपि सदः स्थिताश्च सन्तो गृहिणश्चापि तदीयभक्तिभाजः स्वामिनारायणाय स्वाहा। इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ 41+अधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा। अथ दुर्गपुरमध्यमप्रकरणस्य 9मस्तरङ्गः स्वामिनारायणाय स्वाहा। शकाब्दे विक्रमार्कस्य गजाश्ववसुभूमिते पौर्णमास्यां नभः शुक्ले वचोऽमृतमिदं हरेः स्वामिनारायणाय स्वाहा। तत्र दुर्गपुरे दुर्ग उत्तमस्य महीभृतः वासुदेवालयस्याग्रे स न्यषीदत्सुचक्रके स्वामिनारायणाय स्वाहा। त्यागिभिर्गृहिभिर्भक्तैः बहुभिः परिवेष्टितः आनन्दानन्दमुनिना भक्त्या सम्यक् प्रपूजितः स्वामिनारायणाय स्वाहा। स्वसर्णवुट्टमरुणां कच्छनीं च तथाविधं सन्निषारं परिदधद्धैमसूत्रकटिपटः स्वामिनारायणाय स्वाहा। सस्वर्णसूत्रप्रान्ताग्रं ददत् शीर्षपटोत्तमम् अभ्रामं च स्कन्धपट्टं दक्षदोषिणी च रक्षिकः स्वामिनारायणाय स्वाहा। साधून् पुरःस्थान् सप्रोचे ज्ञानशास्त्रं नृणां हितं तच्छृण्वन्तोऽपि केचित्तु प्राप्नुवन्त्यन्य यथामतिं स्वामिनारायणाय स्वाहा। साकारं भगवन्तं तु ते जानन्ति निराकृतिं सत्यो विधिनिषेधौ च कल्पिताविति साधवः स्वामिनारायणाय स्वाहा। अतो मुमुक्षुभिः पुंभिस्तस्मिन् कृष्णस्तु सा कृतिः वर्णितोऽस्तीति बोद्धव्यं नान्यथा तु कदाचन स्वामिनारायणाय स्वाहा। वचसोऽतिक्रमः क्वापि स्याच्चेत् कृष्णस्य सोत्स्त्वपि तद्रूपत्वबोधस्तु सर्वथा मास्तु कस्यचित् स्वामिनारायणाय स्वाहा। वाक्यातिक्रमदोषस्तु नश्येत् प्रार्थनया हरेः न तन्मूर्तिद्रोहदोषः प्रायश्चित्तशतैरपि स्वामिनारायणाय स्वाहा। यथाशक्ति हरेर्वाक्यं पाल्यमेव मुमुक्षुणा तन्मूर्तिनिश्चयबलं त्वतिरक्षम संशयं स्वामिनारायणाय स्वाहा। सदा साकृतिरेवास्ति कृष्ण एष नराकृतिः सच्चिद्रूपो मायिकाङ्गः स्वतन्त्रो दिव्यविग्रहः स्वामिनारायणाय स्वाहा। सर्वाकृतीनां मूलत्वात् साकृतिश्चाक्षरात् परः कालदीयन्तासोऽस्तीति सर्वोपर्येव बुध्यतां स्वामिनारायणाय स्वाहा।
हेतुः सर्वावताराणां सोऽवतार्यैव वर्तते इति ज्ञेयो न चैवान्यैरवतारैः समो हरिः स्वामिनारायणाय स्वाहा। तस्मिन्नेव ततः प्रीतिः कर्तव्या सुदृढा सदा तय्येव संसृतेर्मोक्षः सर्वेषामस्ति नान्यथा स्वामिनारायणाय स्वाहा। तस्यां सत्यामपि यदि क्वचित् सन्मण्डलाच्युतः स्यात् कश्चित् तदपि प्रान्ते प्राप्नुयात् सपदं हरेः स्वामिनारायणाय स्वाहा। सत्मण्डलस्थोऽपि पुमांस्तद्धीनस्तु विराग्यपि देहान्तेनाक्षरं याति किन्तु लोकांस देवतां स्वामिनारायण स्वाहा। अतः कृष्णस्वरूपस्य रक्ष्यं सर्वाधिकं बलं तेन सर्वार्थसिद्धिः स्यात् तद्रोहः स्यात् किलान्यथा स्वामिनारायणाय स्वाहा। दृष्टान्तम् अत्र कथये ज्येष्ठमध्यमपार्थयोः धर्मशास्त्रबलीपूर्वः कृष्णमूर्तिर्बलोपरः स्वामिनारायणाय स्वाहा। प्रागाश्रितो धर्मशास्त्रं युद्धं नैवेच्छदर्जुनः ततः कृष्णेन युद्धाय स्वबलेनैव योजितः स्वामिनारायणाय स्वाहा। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः स्वामिनारायणाय स्वाहा। इत्युक्तः स स्वकैः साकं निःशङ्को युयुधे रणे लक्षशो जीवहिंसायां नाखिदधृति किञ्चन स्वामिनारायणाय स्वाहा। ब्रह्महत्यादि पापानि शेकुः स्प्रष्टुं च तं न वै कृष्णाश्रयस्येव बलं सर्वथा ददतं तदा स्वामिनारायणाय स्वाहा। क्षत्रियोऽपि रणे हिंसाम् अल्पाम् अपि विधाय च युधिष्ठिरो वृषं खेदं प्राप्तवान् आत्ममोहनं स्वामिनारायणाय स्वाहा। ऋषिभिः सह कृष्णेन बोधितोऽपि न तं जहौ धर्मशास्त्रविदाथासो भीष्मेणातीव बोधितः स्वामिनारायणाय स्वाहा। ततः कथञ्चित् सजहौ शोकं हृदयशोषकं नत्वर्जुन इवोत्साहं प्राप्तवानिति दृश्यतां स्वामिनारायणाय स्वाहा। अतः कृष्णस्वरूपस्य बलं रक्षं दृढं बुधेः तेनैकान्तिकभक्तत्वं तेषां सिद्ध्यति नान्यथा स्वामिनारायणाय स्वाहा। श्रीमद्भागवतस्यापि वर्तते ह्ययमाशयः भक्ता एव च तं सम्यग् विदुर्नत्वपरे नराः स्वामिनारायणाय स्वाहा। नैतावता तु धर्मस्य शङ्कितव्यं हि खण्डनं ज्ञानभक्त्योर्यतः सिद्धिर्धर्मिष्ठस्येव जायते स्वामिनारायणाय स्वाहा। देशकालादिवैषम्यात् क्वचित् धर्मच्युतावपि कृष्णमूर्तिबलान्नैव पातः स्यान्मोक्षवर्त्मनः स्वामिनारायणाय स्वाहा। इत्याशयेन धर्मस्य कृष्णमूर्त्यनुरागतः न्यूनता प्रोच्यते कृष्णभक्तप्रोत्साहनाय वै स्वामिनारायणाय स्वाहा। धर्मच्युतावन्यथा तु भक्त उत्साहवर्जितः यास्यां यथोगतिमिति भक्तौ शैथिल्यमाप्नुयात् स्वामिनारायणाय स्वाहा। सर्वथा तो भगवती प्रीतिरेव मुमुक्षुणा साध्यातयाच्युतस्यापि पूर्णमस्य फलं भवेत् स्वामिनारायणाय स्वाहा। यस्य स्वरूपनिष्ठायां बलं कृष्णस्य वर्तते स एव पक्वः सत्सङ्गी गुणबुद्धिर्मतो परः स्वामिनारायणाय स्वाहा। अस्मिन् कलियुगे घोरे स्थितिरेषाति दुर्लभा तथापि सुलभे वास्ति युद्धवाध्वजुषां नृणां स्वामिनारायणाय स्वाहा। सभास्वस्माकमिदृश्यो जायन्ते नुदिनं तुयाः वार्तास्तास्तु सुराणां च मुनीनामपि दुर्लभाः स्वामिनारायणाय स्वाहा। अति सूक्ष्मा अपि च ताः स्थूलबुद्धिजना अपि सुखेनेवावगच्छन्ति कृष्णस्यैव प्रसादतः स्वामिनारायणाय स्वाहा। अतो भवद्भिस्तु कृतार्थतात्मनां पुण्यं च भाग्यं महदेव बोध्यताम् इति प्रभोस्ते सुधया समं वचो निशम्य सन्ताश्च मुदं प्रपेदिरे स्वामिनारायणाय स्वाहा। इति श्रीशतानन्दमुनिविरचिते श्रीहरिवाक्यसुधासिन्धौ 24अधिकशततमस्तरङ्गः स्वामिनारायणाय स्वाहा। वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरो तमेर्मुदा धर्मनन्दनमहं विचिन्तये।
ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री कृष्णाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री नारायणाय नमः। ओम श्री स्वामीनारायणाय ओम श्री स्वाहा। हरये नमः। ओम श्री स्वामीनारायणाय ओम श्री स्वाहा। हरि कृष्णाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री घनश्यामाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री धार्मिकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री भक्तिनंदनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री बृहत्तधराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम शुद्धाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री राधा कृष्ण इष्ट देवताय नमः। ओम श्री स्वामीनारायणाय ओम श्री स्वाहा। मरुत्सत प्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री काली भैरवाद्यति भीषणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम जितेन्द्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम जिताहाराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम तीव्र वैराग्याय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री आस्तिकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री योगेश्वराय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री योग कला प्रवृत्ते नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री अति धैर्यवते नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री ज्ञानिने नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री परमहंसाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम तीर्थकृते नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। तीर्थिकार्चिताय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। क्षमानिधये नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सदोनिद्राय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री ध्याननिष्ठाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री तपः प्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सिद्धेश्वराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम स्वतंत्राय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम ब्रह्म विद्या प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री पाषंडोच्छेदन पटवे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। स्वस्वरूपाचल स्थितये नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। प्रशांत मूर्तये नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निर्दोषाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम असुर गुरुवादि मोहनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अतिकारुण्यनयनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। उद्धवाध्व प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम महाव्रताय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। साधुशीलाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम साधु विप्र प्रपूजकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अहिंसा यज्ञ प्रस्तोत्रे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। साकार ब्रह्मवर्णाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री स्वामिने नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री कालदोष निवारकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। सत्शास्त्र व्यसनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सद्य स्थिति समाधिकारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री कृष्णार्चा स्थापन कराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री कौलद्विषे नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम कलितारकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। प्रकाश रूपाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निर्दम्भाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। सर्वजीवहितावहाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री भक्ति संपोषकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री वाग्मिने नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम चतुर्वर्ग फलप्रदाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निर्मत्सराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम भक्तवर्मणे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। बुद्धिदात्रे नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अतिपावनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। अबधृते नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। ब्रह्मधाम दर्शकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम अपराजिताय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री आसमुद्रांत सत्कीर्तये नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्रित संस्कृति मोचनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। उदाराय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम सहजानंदाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री साध्वी धर्म प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। श्री कंदर्प दर्पदलनाय नमः। ओम श्री स्वामीनारायणाय ओम श्री स्वाहा। वैष्णव कृतकारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री पंचायतन सन्मानाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम श्री नैष्ठिक व्रत पोषकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। प्रगल्भाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम निःस्पृहाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। सत्य प्रतिज्ञाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा। भक्तवत्सलाय नमः। ओम श्री स्वामीनारायणाय स्वाहा। ओम अरोषण
ભૂષણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. દીર્ઘદર્શિને નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ષડૂર્મિ વિજયક્ષમાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. નિરહંકર્તયે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. અદ્રોહાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઓમ ઋજવે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સરોપકારકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. નિયામકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ઉપશમસ્થિતયે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઓમ વિનયવતે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ગુરુવે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. અજાતવૈરિણે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. નિર્લોભાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. મહાપુરુષાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્યાત્મદાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સખંડિતાર્ષ મર્યાદાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. વ્યાસ સિદ્ધાંત બોધકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. મનોનિગ્રહ યુક્તિજ્ઞાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. યમદૂત વિમોચકાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. પૂર્ણકામાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સત્યવાદિને નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ગુણગ્રાહિણે નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. ગતસ્મયાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સદાચાર પ્રિયધરાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. પુણ્ય શ્રવણ કીર્તનાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઓમ સર્વમંગલ સદરૂપનાના ગુણ વિચેષ્ટિતાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્વામિનારાયણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્વામિનારાયણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ સ્વાહા. સ્વામિનારાયણાય નમઃ. ઓમ શ્રી સ્વામિનારાયણાય સ્વાહા. ઇતિ શ્રી જનમંગલનામાવલી સમાપ્તા. જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુનામી પ્રભુ જય સદગુરુ સ્વામી ચરણ સરોજ તમારા વંદુ કર જોડી પ્રભુ વંદુ કર જોડી ચરણે શીશ ધરાથી ચરણે શીશ ધરાથી દુઃખ નાખ્યા તોડી પ્રભુ જય સદગુરુ સ્વામી નારાયણ નર ભ્રાતા દ્વિજ કુળ તનુ ધારી પ્રભુ દ્વિજ કુળ તનુ ધારી પામર પતિત ઉધાર્યા પામર પતિત ઉધાર્યા અગણિત નર નારી પ્રભુ જય સદગુરુ સ્વામી નિત્ય નિત્ય નૌતમ લીલા કરતાય વિનાશી પ્રભુ કરતાય વિનાશી 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પ્રભુ જય સદગુરુ સ્વામી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરશે પ્રભુ જય સદગુરુ સ્વામી આયવસર કરુણા નિધિ કરુણા બહુ કીધી વાલે કરુણા બહુ કીધી મુક્તાનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી સીધી जय सदगुरु स्वामी। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।